नमस्कारः। संस्कृत अध्ययनार्थं भवतां सर्वेषां स्वागतमस्ति। अद्य संस्कृत अध्ययनस्य 12 दिने वयं स्मः। अद्य नूतनं पाठं पठामः। भवतः नाम सुशान्तः वा? आम्, मम नाम सुशान्तः। उत्तमं, सुशान्तः अस्ति। अभिज्ञापत्रम् अस्ति, सुशान्तः अस्ति। सुशान्तस्य अभिज्ञापत्रं। कस्य अभिज्ञापत्रं? सुशान्तस्य अभिज्ञापत्रम्। उत्तमं। हस्तघटी। कस्य हस्तघटी? सुशान्तस्य हस्तघटी। कस्य हस्तघटी? सुशान्तस्य हस्तघटी। लेखनी अस्ति वा? अस्ति। लेखनी। कस्य लेखनी? सुशान्तस्य लेखनी। कस्य लेखनी? सुशान्तस्य लेखनी। दूरवाणी। सुशान्तस्य दूरवाणी। कस्य दूरवाणी? सुशान्तस्य दूरवाणी। सुशान्तः सुशान्तस्य। बालकः बालकस्य। रामः रामस्य। गोपालस्य। अर्जुनः अर्जुनस्य। उदयस्य। अरुणस्य। राहुलस्य। रमेशस्य। सीतायाः। उमायाः। शारदायाः। मधुरायाः। सुवर्णायाः। चन्दनायाः। पार्वत्याः। गौर्याः। गायत्र्याः। जनन्याः। सुशान्तः सुशान्तस्य। बालकस्य। बालिकायाः। राधायाः। जनन्याः। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः। कृष्णः पुत्रः प्रद्युम्नः। कृष्णस्य पुत्रः प्रद्युम्नः। रामः पुत्रः कुशः। रामस्य पुत्रः कुशः। शिवः पुत्रः गणेशः। शिवस्य पुत्रः गणेशः। अर्जुनः पुत्रः अभिमन्युः। अर्जुनस्य पुत्रः अभिमन्युः। रघुवंशं पुस्तकस्य नाम। रघुवंशं लेखकः कालिदासः। रघुवंशस्य लेखकः कालिदासः। गोदानं लेखकः प्रेमचन्द्रः। गोदानस्य लेखकः प्रेमचन्द्रः। रामायणं लेखकः वाल्मीकिः। रामायणस्य लेखकः वाल्मीकिः। पुराणं लेखकः व्यासः। पुराणस्य लेखकः व्यासः। अर्थशास्त्रं लेखकः चाणक्यः। अर्थशास्त्रस्य लेखकः चाणक्यः। सीता पतिः रामः। सीतायाः पतिः रामः। राधा पतिः कृष्णः। राधायाः पतिः कृष्णः। उमा पतिः शिवः। उमायाः पतिः शिवः। गीता पतिः राघवः। गीतायाः पतिः राघवः।
सुभद्रा पतिः अर्जुनः सुभद्रायाः पतिः अर्जुनः पार्वती पुत्रः गणेशः पार्वत्याः पुत्रः गणेशः कुन्ती पुत्रः युधिष्ठिरः कुन्त्याः पुत्रः युधिष्ठिरः माद्री पुत्रः नकुलः माद्र्याः पुत्रः नकुलः कैकेयी पुत्रः भरतः कैकेय्याः पुत्रः भरतः गान्धारी पुत्रः दुर्योधनः गान्धार्याः पुत्रः दुर्योधनः मंडोदरी पुत्रः मेघनादः मंडोदर्याः पुत्रः मेघनादः रामः रामस्य गोपालः गोपालस्य सीता सीतायाः राधा राधायाः पार्वती पार्वत्याः जननी जनन्याः उत्तमम् एवं संस्कृतस्य अध्ययनार्थम् अस्माकं चैनल भवन्तः सब्स्क्राइब कुर्वन्तु अग्रिमकक्षायां वयं तोपि नूतनं पाठं पठामः यू कैन राइट अ सेंटेंस इन अवर कमेंट बॉक्स धन्यवादः।